ॐ नमः सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय च रुद्राय रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः च नमो नमश्च च नमस्ताम्राय ताम्राय नमश्च च नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय च रुणाय रुणाय च ताम्राय ताम्राय च रुणाय चारुणाय रुणाय च चारुणाय च चारुणाय च चारुणाय च अरुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः च नमो नमश्च च नमः शङ्गाय शङ्गाय नमश्च च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये च पशुपतये पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये च नमो नमश्च च नम उग्रायोग्राय नमश्च च नम उग्राय नम उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय च चोग्रायोग्राय च भीमाय भीमाय चोग्रायोग्राय च भीमाय च भीमाय भीमाय च भीमाय च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः च नमो नमश्च च नमो अग्रे वधाय अग्रे वधाय नमश्च च नमो अग्रे वधाय नमो अग्रे वधाय अग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च अग्रे वधाय अग्रे वधाय च दूरे वधाय दूरे वधाय च अग्रे वधाय अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय च दूरे वधाय दूरे वधाय च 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 दूरे वधाय दूरे वधाय च नमो नमश्च दूरे वधाय च नमः दूरे वधायेति दूरे वधाय च नमो नमश्च च नमो हन्त्रे हन्त्रे नमश्च च नमो हन्त्रे नमो हन्त्रे हन्त्रे नमो नमो हन्त्रे च हन्त्रे नमो नमो हन्त्रे च हन्त्रे च हन्त्रे हन्त्रे च हनीजसे हनीजसे च हन्त्रे हन्त्रे च हनीजसे च हनीजसे हनीजसे च हनीजसे च हनीजसे च हनीजसे च हनीजसे च हनीजसे हनीजसे च नमो नमश्च हनीजसे हनीजसे च नमः च नमो नमश्च च नमो वृक्षेभ्यो वृक्षेभ्यो नमश्च च नमो वृक्षेभ्यः नमो वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः
वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराग ताराग नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराज हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराग ताराग नमो नमस्ताराग नमो नमस्ताराग नमो नमस्ताराग नमः ताराग नमो नमस्ताराग ताराग नमः शम्भवे शम्भवे नमस्ताराग ताराग नमः शम्भवे नमः शम्भवे शम्भवे नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे चमयो भवे मयो भवे च चमयो भवे च चमयो भवे च चमयो भवे च मयो भवे च चमयो भवे मयो भवे च नमो नमश्च मयो भवे मयो भवे च नमः मयो भव इति मयः भवे च नमो नमश्च च नमः शङ्कराग शङ्कराग नमश्च च नमः शङ्कराग नमः शङ्कराग शङ्कराग नमो नमः शङ्कराग च शङ्कराग नमो नमः शङ्कराग च शङ्कराग च शङ्कराग शङ्कराग च मयस्कराग मयस्कराग च शङ्कराग शङ्कराग च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराग च मयस्कराग च मयस्कराग च मयस्कराग च मयस्कराग च मयस्कराग मयस्कराग च नमो नमश्च मयस्कराग मयस्कराग च नमः मयस्करायेति मयः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराग शिवतराग च शिवाय शिवाय च शिवतराग च शिवतराग शिवतराग च शिवतराग च शिवतराग च शिवतराग च शिवतराग च शिवतराग शिवतराग च नमो नमश्च शिवतराग शिवतराग च नमः शिवतराजेति शिवतराज च नमो नमश्च च नमस्तीर्थ्याज तीर्थ्याज नमश्च च नमस्तीर्थ्याज त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षे यवामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा जनयते वसङ्करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवा एते स्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्यनिर्वपति इयं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ॐ शान्तिः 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 आभिर्गेर्भिर्यदतो न ऊनमाप्यायज हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रा रुजासि भूयिष्ठभाजो अधते स्याम
ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु।